पद्यानि पश्चात्तापनिवृत्त्यर्थं परित्यागो विचार्यते समार्गद्विषये प्रोक्तो भक्तव्याने विशेषतः कर्ममार्गेण कर्तव्यः सुतरां कलिकालतः अत आदौ भक्तिमार्गे कर्तव्यत्वाद्विचारणा श्रवणादि प्रसिद्ध्यर्थं कर्तव्यश्चेत् सनिष्यते सहायसङ्गसाध्यत्वात् साधनानाञ्च रक्षणात् अभिमानान्नियोगाच्च तद्धर्मैश्च विरोधतः ग्रहादेवादकत्वेन साधनार्थं तथा यदि अग्रे तादृशैरेव सङ्गो भवति नान्यथा स्वयं च विषयाक्रान्तः पाषण्डी स्यात्तु कालः विषयाक्रान्तदेहानां नावेशः सर्वदा हरे अतोऽत्र साधने भक्तौ नैव त्यागः सुखावः विरहानुभवार्थन्तु परित्यागः प्रशस्यते स्वीयबन्धनिवृत्त्यर्थं द्वेषस्तोत्र न चान्यथा कौण्डिन्यो गोपिका प्रोक्ता गुरवः साधनं च तत् भावो भावनया सिद्ध साधनं नान्यदिश्यते विकलत्वं तथा स्वास्थ्यं प्रकृतिः प्राकृतं नहि ज्ञानं गुणाश्च सततं तस्य समानस्य बाधका सत्यलोके स्थितिर्ज्ञानात् संन्यासेन विशेषितात् भावना साधनं यत्र फलं चापि तथा भवेत् तादृशा सत्यलोकादौ तिष्ठन्त्येव न संशय बहिश्चेत् प्रकटस्वात्मा वह्निवत् प्रविशेद्यदि तदैव सकलो बन्धो नाशमेति न चान्यथा गुणास्तु सङ्गराहित्यात् जीवनार्थं भवन्ति भगवान् फलरूपत्वात् नात्र बाधकयिष्यते स्वास्थवाक्यं न कर्तव्यं दयालुर्न विरुध्यते दुर्लभोऽयं परित्यागः प्रेम्णा सिद्ध्यति नान्यथा ज्ञानमार्गे तु संन्यासो विविधोऽपि ज्ञानार्थमुत्तराङ्गं च सिद्धिर्जन्मशतैः परम् ज्ञानं च साधनापेक्षं यज्ञादिश्रवणान्मतम् अतः कलौ स संन्यासः पश्चात्तापाय नान्यथा पाषण्डित्वं भवेच्चापि तस्मात् ज्ञानेन सन्न्यसेत् सुतरां कलिदोषाणां प्रबलत्वादिति स्थितिः भक्तिमार्गेऽपि चेद्दोष तदा किं कार्यमुच्यते अत्रारम्भेन नाशः स्यात् दृष्टान्तस्याप्यभावत स्वास्थ्यहेतो परित्यागात् बाधकेनास्य सम्भवेत् हरिरत्र न शक्नोति कर्तुं बाधा कुतो परे अन्यथा मातरो बालान् न स्तन्यै कुपुषु क्वचित् ज्ञानिनामपि वाक्येन न भक्तं मोहयिष्यति आत्मप्रदः प्रियश्चापि किमर्थं मोहयिष्यति तस्मादुक्तप्रकारेण परित्यागो विधीयताम् अन्यथा भ्रश्यते स्वार्थात् इति मे निश्चितामपि इति कृष्णप्रसादेन वल्लभेन विनिश्चितम् संन्यासवर्णं भक्तौ अन्यथा पतितो भवेत् इति श्रीवल्लभाचार्य विरचितः संन्यास। यच्च दुःखं यशोदाया नन्दादीनाञ्च गोकुले गोपिकानां तु यद्दुःखं तद्दुःखं स्यान्मम क्वचित् गोकुले गोपिकानाञ्च सर्वेषां व्रजवासिनां यत्सुखं समभूत् तन्मे भगवान् किं विधास्यति उद्धवागमने जातः उत्सवस्सु महान्यथा वृन्दावने गोकुले वा तथा मे मनसि क्वचित् महतां कृपया यावत्
स्निग्धभोजनरूक्षवत् गुणगाने सुखावाप्ति गोविन्दस्य प्रजायते यथा तथा शुकादीनां नैवात्मनि कुतोऽन्यतः क्लिश्यमानान् जनान् दृष्ट्वा कृपायुक्तो यदा भवेत् तदा सर्वं सदानन्दम् हृदिस्थं निर्गतं बहिः सर्वानन्दमयस्यापि कृपानन्दस्तु दुर्लभः हृद्गतस्वगुणान् श्रुत्वा पूर्णप्लावयते जनान् तस्मात् सर्वं परित्यज्य निरुद्धैः सर्वदा गुणा सदानन्दपरैर्येया सच्चिदानन्दता तत अहं निरुद्धो रोधेन निरोधपदवीं गत निरुद्धानां तु रोधाय निरोधं वर्णयामि ते हरिणा ये विनिर्मुक्ता ये मग्ना भवसागरे ये निरुद्धास्त एवात्र मोदमायान्त्यहर्निशम् संसारावेश दुष्टानाम् इन्द्रियाणां हिताय वै कृष्णस्य सर्ववस्तूनि भूम्नैशस्य योजयेत् गुणेष्वाविष्टचित्तानां सर्वदा मुरवैरिण संसारविरहक्लेशौ न स्यातां हरिवत्सुखम् तदा भवेद्दयालुत्वम् अन्यथा क्रूरता मता बाधशङ्कापि नास्त्यत्र तदध्यासोऽपि सिद्ध्यति भगवद्धर्मसामर्थ्यात् विरागो विषये स्थिर गुणैर्हरिसुखस्पर्शात् न दुःखं भाति कदाचित् एवं ज्ञात्वा ज्ञानमार्गात् उत्कर्षो गुणवर्णने अमत्सरैरलुब्धैश्च वर्णनीया सदा गुणा हरिमूर्तिस्तदा ध्येया संकल्पादपि तत्र हि दर्शनं स्पर्शनं स्पष्टं तथा कृतिगति सदा श्रवणं कीर्तनं स्पष्टं पुत्रे कृष्णप्रिये रति कायोर्मलांशत्यागेन शेषभागं तनो नयेत् यस्य वा भगवत्कार्यं यदा स्पष्टं न दृश्यते तदा निग्रहस्तस्य कर्तव्य इति निश्चय नातः परतरो मन्त्र नातः परतरस्तव नातः परतरा विद्या तीर्थं नातः परात्परम् इति श्रीवल्लभाचार्य प्रकटितं निरोधलक्षणं सम्पूर्णम् यादृशी सेवना प्रोक्ता तत्सिद्धौ फलमुच्यते अलौकिकस्य दाने हि साध्यसिद्धेन्मनोरथ फलं वाच्यधिकारो वा न कालोऽत्र नियामक उद्वेगः प्रतिबन्धो वा भोगो वा स्यात्तु बाधकम् अकर्तव्यं भगवतः सर्वथा चेद्गतिर्नहि यथा वा तत्त्वनिर्धारो विवेकस्साधनं मतम् बाधकानां परित्यागो भोगेत्येकं तथा परम् निष्प्रत्यूहं महान् भोगो प्रथमैर्विशते तदा सविघ्नोऽल्पो भासकः स्यात् फलादेशौ सदा मतौ द्वितीये सर्वथा चिन्ता त्याज्या संसारनिश्चयात् न स्वाध्येदाकृता नास्ति तृतीये बाधकं ब्रह्म अवश्येयं सदा भार्या सर्वमन्यन्मनोभ्रम तदीयैरभितत्कार्यं पुष्टौ नैव विलम्बयेत् गुणक्षोभेऽपि द्रष्टव्यम् एतदेवेति मे मति कुसृष्टिरत्र वा काचित् उत्पद्येत स वै भ्रम इति श्रीवल्लभा